अथ चतुर्दशः सर्गः ततः सचिवैः सार्धम् षड्भिर्नित्यबलोद्धतः महोदरप्रहस्ताभ्याम् मारीचशुकशारणैः धूम्राक्षेण च वीरेण नित्यम् समरगर्धिना वृतः सम्प्रययौ श्रीमान् क्रोधाल्लोकान् दहन्निव पुराणि स नदीः शैलान् वनान्युपवनानि च अतिक्रम्य मुहूर्तेन कैलाशम् गिरिमागमत् सन्निविष्टम् गिरौ तस्मिन् राक्षसेन्द्रम् निशम्यतु युद्धेप्सु तम् कृतोत्साहम् दुरात्मानं समन्त्रिणम् यक्षानशेकुः संस्थातुं प्रमुखे तस्य रक्षसः राज्ञो भ्रातेति विज्ञाय गता यत्र धनेश्वरः ते गत्वा सर्वमाचख्युर्भ्रातुस्तस्याचिकीर्षितम् अनुज्ञातायुर्हृष्टा युद्धाय धनदेन ते ततो बलानाम् सङ्क्षोभो व्यवर्धत इवो दधेः तस्य नैरृतराजस्य शैलम् सञ्चालयन्निव ततो युद्धम् समभवत् यक्षराक्षरसङ्कुलम् व्यथिताश्चाभवंस्तत्र सचिवा राक्षसस्य ते स दृष्ट्वा तादृशम् सैन्यम् दशग्रीवो निशाचरः हर्षनादान् बहून् कृत्वा स्वक्रोधादभ्यधावत् ये तु ते राक्षसेन्द्रस्य सचिवा घोरविक्रमाः तेषाम् सहस्रमैकैको यक्षाणाम् समयोधयत् ततो शक्तितो शक्तितोमरैः हन्यमानो दशग्रीवस्तत्सैन्यम् समगाहत सोऽच्छ्वासवत्तत्र बध्यमानो दशाननः वर्षद्भिरिव जीभूतैर्धाराभिरवरुध्यत न चकारव्यथाम् चैव यक्षशस्त्रैः समाहतः महीधर इवाम्भोधैर्धाराशतसमुक्षितः स महात्मा समुद्यम्य कालदण्डोपमाम् गदाम् प्रविवेश ततः सैन्यम् नयन् यक्षान्यमक्षयम् सकक्षमिव विस्तीर्णम् शुष्केऽन्धनमिवाकुलम् बातेनाग्निरिवादीप्तो यक्षसैन्यम् तैस्तु तत्र महामात्यैर्महोदरशुकादिभिः अल्पावशेषास्ते यक्षाः कृता वातैरिवाम्बुदाः केचित्समाहता भग्नाः पतिताः समरेक्षितौ ओष्ठांश्च दशनैस्तीक्ष्णै रदशन्कुपितारणे भ्रान्ताश्चान्योन्यमालिङ्ग्य भ्रष्टशस्त्रारणादिरे सीदन्ति च तदा यक्षाः कूला इव जले नः हतानाम् गच्छताम् स्वर्गम् युध्यतामथ धावताम् नवभूवांतरं न बभूवान्तरम् दिवि समालक्ष्य यक्षेन्द्रांस्तु महाबलान् धनाध्यक्षो महाबाहुः प्रेषयामास यक्षकान् एतस्मिन्नन्तरे राम विस्तीर्णबलवाहनः प्रेषितोऽन्यपतद्यक्षो नाम्ना संयोधकण्टकः तेन चक्रेण मारीचो। विष्णुने वरणे हतः पतितो भूतले शैलात् क्षीणपुण्य इव ग्रहः ससंज्ञस्तु मुहूर्तेन सोऽश्रम्य निशाचरः तं यक्षम् योधयामास स च भग्नः प्रदुद्रुवे ततः काञ्चन चित्राङ्गम् वैदूर्यरजतोऽक्षितम् मर्यादाम् प्रतिहाराणाम् तोरणान्तरमाविशतु तम् तु राजन्दशग्रीवम् प्रविशन्तम् निशाचरम् सूर्यभानुरिति ख्यातो द्वारपालोऽन्यवारयतु स बार्यमाणो यक्षेण प्रविवेशनिशाचरः यदा तु वारितो राम न व्यतिष्ठत्सराक्षसः ततस्तोरणमुत्पाट्य तेन यक्षेण ताडितः रुधिरम् प्रस्रवन्भाति शैलो धातुश्रवैरिव स शैलशिखराभेण तोरणेन समाहतः जगामनो क्षतिं वीरो वरदानात् स्वयम्भुवः तेनैव तोरणेनाथ यक्षस्तेनाभिताडितः नादृश्यत तदा यक्षो भस्मीकृततनुस्तदा ततः प्रदुद्रुवुः सर्वे दृष्ट्वा रक्षः पराक्रमम् ततो नदीर्गुहाश्चैव विविशुर्भयपीडिताः त्यक्तप्रहरणाः श्रान्ता विवर्णवदनास्तदा इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे चतुर्दशः सर्गः